ॐ नमो भगवते वासुदेवाय ॐ श्रीकृष्णपरमात्मने नमः ॐ शक्रेण संयतिहतोऽपि भलिर्महात्मा शुक्रेण जीवितनुक्रतुवर्धितोष्म क्रान्तिमान्भयनिलीनसुरां त्रिलोकीं चक्रेवशेष तव चक्रमुखादभीता पुत्रार्तिदर्शनवशाददितिर्विषण्णा तं काश्यपं निजपतिं शरणं प्रभन्ना त्वत्पूजनं तदुदिदं हि पयोव्रदाख्यं साध्वादशाहमचर त्वयि भक्तिपूर्णा तस्या त्वयि निलीनमतेरमुष्या श्यामश्चधुर्भुजवभुस्वयमाविरासी नम्रां च तामिह भवत् तनयो भवेयम् गोप्यमधीक्षणमिति प्रलपन्नयासि त्वं काश्यपे तपसि सन्निदत्तधानिं प्राप्तोऽसि गर्भमदिते प्रणुतो विधात्रा प्रासूत च प्रकटवैष्णवदिव्यरूपम् सा द्वादशी श्रवणपुण्यदिने भवत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द त्वं काश्यपे तपसि सन्निददत्तधानीं प्राप्तोऽसि गर्भमदिते प्रणुतो विधात्रा प्रासूत च प्रकटवैष्णवदिव्यरूपं सा द्वादशी श्रवणपुण्यदिने भवन्दम् पुण्याश्रमं तमभिवर्षति पुष्पवर्षैर्हर्षाकुले सुरकुले कृततूर्यकोशे बद्ध्वाञ्जलिं जय जयेतिनुदपितृभ्यां त्वं तत्क्षणे पडुतमं वडुरूपमाधा तावत् प्रजापतिमुखैरुपनीयमौजीदण्डाजिनाक्षवलयाधिभिरर्च्यमान दे प्रास्थिता बलिगृहं प्रकृताश्वमेतं गात्रेण भाविमहिमोचितगौरवं प्रा्यावृण्वतेव धरणीं चलयन्नयासि क्रं परोष्मतिरणार्तमिवा दण्डं च दानवजनेष्विव सन्निधातुं तां दशालामासे दुषि त्वयि भास्वान् किमेष दहनो नु सनत्कुमारो योगीनुकोऽयमिति शुक्रमुघैशङ्खे आनीतमाशुभृगुभिर्मः साभिभूतैस्त्वा रम्यरूपमसुरपुलकावृताङ्ग भक् त्या समेत्य सुकृती परिणिज्य पाधौ तक्तोऽयमन्वदृतमूर्धनितीर्थतीर्थम् प्रह्लादवंश जदया क्रतुभिर्द्विजेषु विश्वासतोनुततितं दिदिजोऽपि लेभे यत् ते पदाम्भोगिरिशस्य शिरोभिलाळ्यं सत्वं विभो गुरुपुरालय पालयेदा सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दगोविन्दा